ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया वायुवस्वारस्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसूवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवे पर्जन्यसूवरीः पुत्रवत्वाय मे सुता अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजीदागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानस्यन्तमा भवन्तु। दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी। स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते। सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्या पाकविशेषेण स्मृतं कालविशेषणं न देव प्रभवात् काचित् अक्षय्या आस्यन्दते यदा तान्नद्योऽभिसमायन्ते सोरुस्सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगश्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुं हि शिरो नानामुखे कृत्स्नं तद्रुतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितद्वेव दिह्यते। शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति सुक्रन्ते अन्यद्ययतन्ते अन्यतो विषुरूपे अहनिध्यौरिवासि विश्वाहि माया अवशिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात्। एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्द उत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु। साकञ्जानागुं सप्ततमाहुरेकजं षडुध्यमा ऋषयो देवजायिति तेषामिष्टानि विहितानि धामसः स्तात्रे रेजन्ते विकृतानि रूपसः कोरुमर्या अमिधितः सखा सखायमब्रवीत्। जहाको अस्मधीशते यस्तित्याजसखिविदगुं सखायं न तस्य वाच्यविभागो अस्ति। यदैगुं शृणोत्यलकगुं शृणोति न हि प्रवेत सुकृतस्य पन्तामिति ऋतुर्ऋतुनानुध्यमानः विननादाभिधावः षष्ठ्यत्रिगुंशकावल्गाः शुक्लकृष्णौ शजाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनाधयतेत्यन्यानु अमोघश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः। ऋतूनान्तन्निबोधत शुक्लवासारुध्वगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरेणं कर्मफलं वरुषाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेना आव्यधयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतश्चाश्च चक्षुषी या वै प्रजा भृगस्यन्ते संवत्सरात्ता भृगस्यन्ते या प्रतितिष्ठन्ति संवत्सरेता प्रतितिष्ठन्ति वरुषाभ्य इत्यर्थः। अक्षिदुःखोऽत्तितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्घनन्नास्थि ऋभूणान्तन्निबोधत कनकाभानिवासागुंसि अहतानि निबोधत अन्नमसृणीतमृज्मीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अविधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्घनाः अमुतो जेतुमिषुमुखमिव सन्नद्दाः सहदृशेह अपद्वस्तैर्वस्तिवर्णैरिव विशिकासक्कवर्धिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव रोहिणी हेमतच्चक्षुषे विद्यातु अक्ष्णयो ओहक्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वयेक्षत यः जीविकामपरिपश्यन् तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रधा आवृणे अतिताम्राणि वासागुंसि अस्ति वज्नि च तघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्छन विद्यते दिव्यस्यैकादनुरात्निः पृथिव्यामपराश्रिता तस्येन्द्रो वह्निरूपेण धनुर्ज्यामशिनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव संयोर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्निः शिरवुत्पिपेष सप्रवर्घ्यो भवतु तस्माद्यः सप्रवर्घ्येन यज्ञेन यजते रुद्रस्य सशिरः प्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद। अत्योर्ध्वाक्षोतिरश्चातुं शिशिरप्रदृश्यते नैव रूपं न वासागुंसि न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हिग्गस्रातः सतत्तद्देवलक्षणं सतस्तद्देवलक्षणं लोहितोर्हिषाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषि न्यञ्जलिकां त्वं करोषि निजानुकां निजानुकामेऽन्यञ्जलिका अमीवाचमुपासतामिति तस्मै सर्वर्तवो नमन्ते मर्यादाकरत्वात् प्रपुरोधा ब्राह्मण आप्नोति य एवं वेद। सकलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति। अवद्रप्सो अगुं सुमतिमतिष्ठतु इयान कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः सच्याधमन्तम् उपस्नुहितं रुमणामदध्रामिति एतयैवेन्द्रस्थलावृक्ष्या सह असुरान् परिवृश्यति। पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरोऽधिवहञ्चं तामन्ववस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् यत्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अदवोर्ध्वगुं सनिर्वचनाः। आरोहो भ्राजपटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभाषः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अणपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति। यत्ते शिल्पं कश्यपरोचनावतु इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिताः सप्तसाकम् तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति म्रस्ता कर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः। अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः। आनुश्रविक एव नौकस्यप इति उभौ वेद इति न हि सेकुमिव महामेरुं गन्तुम्। अपश्यमहमेधः सूर्यमण्डलं परिवर्तमानं गार्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्च जहतं भ्राजपटरपतङ्गानिहने तिष्ठन्नातपन्ते तस्मादिहतप्त्रितपाः अमुत्रेतरे तस्मादिहातप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिभिर्दक्षिणावानु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तत्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोताररुद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रतायाम् एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति। यद्ध्यावयन्द्रते शतगुं शतं भूमिः उत स्युः न त्वा वज्रन् सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनान्नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तुषश्चेति वेदमभ्रन्निविशते वायगुं संवत्सरोमितः वाहक्वेयं देवरात्रि क्व मासा ऋतवश्रिताः अर्धमासारुमुहूर्ताः निमेषास्तुटिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते विद्युः सूर्ये समाहिता अनवर्णे इमे भूमि इयं चासौ चरोधसि गग्गस्वितत्रान्तराभूतं येने मे विद्रुते उभे विष्णुना विद्रुते भूमि इति वत्सस्य वेदना इरावती देनुमतेः भूतं सोऽयवसनी मनुषे दशस्ये। व्यष्टब्नाद्रोदसी विष्णवेते दाधर्दपृथिवीमभितो मयूखैः। किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम्। पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानन्तु मध्यमम्। अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगा परं मृत्युं पापा संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः। ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः। त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्तासतो गृहान् कस्य पादितिताः सूर्याः पापा निघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यथा पुण्यस्य कर्मणः। अपान्यपादकेशासः तत्र ते योनिजा जनाः कृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः असातिका क्रिमय इव ततः पूयन्ते वासवैः। अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति। आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यात्। अदाग्नेरष्टपुरुषस्य तस्यैषा भवति। अग्नेनय सुफताराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नमवक्तिं विदेमेति। अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति। यतद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलाश्चिश्च पीतकाश्चिश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य पभ्राजमानाव्यवधाताः याश्च वासुकि वैद्युताः रजता परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति एवं वेद सहोवाच व्यासः पाराशर्यः विद्युद्वदमेवाहं मृत्युमयेच्छमिति न त्वकामगुं हन्ति एवं वेद। अदगन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्भारिः अस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति एवं वेद। गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूविषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिकदव्याख्याताः ताननुक्रमिष्यामः। वराहवस्वतपसः। विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमे शिमिविद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिरिति ये तयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तुप्तासः ब्रह्मणा वीर्यावत शिवान प्रदिशो दिशः तच्चयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे सोमप असोमप इति निगधव्याख्याताः। सहस्रवृदियं भूमिः परं व्योम सहस्रवृतौ अश्विना भुज्यूना सत्या विश्वस्य जगतस्पति जाया भूमिपतिर्व्योमा मिथुनन्ता अतुर्यतुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुमं शुक्रं वामन्यद्यजतं वामन्यतु विषुरूपे अहनी द्यौरिवस्तः विश्वाहि माया अवदस्वधावन्तौ भद्रा वा आं पोषणा विहरातिरस्तु वासा आत्यौ चित्रौ जगतो निदानौ द्यावा भूमि शरदः सकुंसकायौ तावस्विना रासभा आस्वाहवं मे स्वस्पति आगतगुं सूर्यया सह तिग्रोहभुज्युमस्विनोदमेघे रयिन्न कश्चिन्मम्रुवा अवाहाः तमोहतुर्नौभिरात्मन्वतीभिः अन्तरिक्षप्रभिरबोधकाभिः तिस्रः क्षपस्थिरः तिव्रजद्भिः नासत्या उज्जुमोहतु पतङ्गैः समुद्रस्य दन्वन्नार्ध्रस्य पारे त्रिभिरथैः शतपद्भिः सवितारं वितन्वन्तम् अनुबध्नाति सांभरः आपपूरशम्भरश्चैव सवितारे पसो भवतु त्रिगुं सुतुप्तं विदित्वैव बहुसोमगिरं वसि अन्वेति उद्ग्रोवक्रियान्तम् आयसोयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽध्योत्योतः वाचोघा पिपाति ततु सतद्गोभिस्तवात्येत्यन्ने रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौस्तौ अश्विनां ते एतेऽध्युपृथिव्योः अहरहर्गर्भं ददाधे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्न्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रस्य वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्माशनीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्री गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयिष्णुप्रजया सपशुविश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यपुण्यस्य वत्सः अथ पवित्राङ्गिरसः। पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महः समुद्रं वरुणस्तिरोधदे धीरा इच्छे कुरुद्धनुरेष्वारभम् पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासत ब्रह्मादेवानाम् असतः सद्येततक्षुः असतः रसयः सप्त्रात्रिश्च यतो सर्वे त्रयो अगस्त्यश्च नक्षत्रैः संकृतो वसन् अदसवितुस्यावास्वस्यावर्तिकामस्य अमीयरुक्षा निहता स उच्च नक्तन्ददृश्ये गृहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विशाकश्चन्द्रमा नक्षत्रमेति तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरं भगस्य धीमहि अपागूहत सवितातृभीणो सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे नपुगुंसकुम्भुमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजेयक्षियष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अणुबन्ध्योऽस्म्यहं विभुः स्त्रियः सतीः तावुमे पुगुंस आहुः पश्य दक्षन्वान्न विचेतधन्तः कविर्यः पुत्रः स इमाचिकेत यस्ताविजानात् सवितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवप्रत्यमुञ्चतु तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्चाखं वृक्षय्यो वेद सम्प्रति न स जातु जनश्रद्धध्यात् मृत्युर्मामारयादितिः अहितगुं रुदितं गीतं वीणापनपलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि तत् अतृष्यग्तृष्यध्यायतु अस्माज्जाता मे विदूचरन् पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्धतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् मिथौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्नेरदन्तिष्ठ एका आस्वमेकयोजनम् एकचक्रमेकधुरं वातद्राजिगतिं विभो नरिष्यति नौ यदते नास्याक्षो यातु सज्जति यच्वेतान् रोहितागुश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्ठये विगुंसत्या च त्रिशभिश्च भासे त्रिगुंसता च न यद्दिर्वायविहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरशङ्क्रुधीं वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्त्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः ददन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निये मुरिन्नपासिनः निदन्वेवताम् इमीम् अणुभिश्च महद्भिश्च निगृस्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुको अग्निर्विभ्राष्ठिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः। मेषवृषणमस्वस्य मेने मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वा इहागताः वसवक्पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्रास्वा आस्ताम्ररदाः ताम्रवर्णा आस्तदासिताः दण्डहस्ता आक्कादग्धतः इतो रुद्राः पराङ्गताः उक्तग्रस्तानं प्रमाणं च पुरयितां बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रदेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेषो वासागुंसि च कालावयवानामितप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठौ रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उधरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्थरणमसि ब्रह्मण उपस्तरणमसि। अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु। अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु। अष्टयोनीमष्टपुत्राम् अष्टपत्नीममों दिवम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु। सुत्रामाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परीं देवाम् उपप्रैः सप्तभिः परमार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रैत्यूर्व्यं युगं प्रजायै मृत्यवेततु परमार्ताण्डमाभरदिति ताननुक्रमिष्यामः। मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वागुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिशतो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राणाप्रत्यः अदपुरुषः सप्तपुरुषः। योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजाया मा पशूनां मा मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजाया मा पशूनां मा मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजाया मा पशूनां मा मम प्राणैरापूरिष्टाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजाया मा पशूनां मम प्राणैरपक्षेष्टाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजाया मा पशूनां माम प्राणैरपप्रसुपतमसृपताम् इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजाया मा पशूनां मम प्राणैरपप्रसुपतमसृपताम् इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजाया मा पशूनां मम प्राणैरपप्रसुपतमसृपताम् अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजाया मा पशूनां मम प्राणैरपप्रसुपमसृपाम् इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूणां मामप्राणैरपप्रसुपमोऽसृपा इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूणां मामप्राणैरपप्रसुपमोऽसृपा ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगुं रेढ्वम् अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्थाने स्वदेहसा भाणीं रुद्राणामादित्यानागस्थाने स्वदेहसा भाणीम् आदित्यानामादित्यानागस्थाने स्वदेहसा भाणीं सतागुं सत्यानाम् आदित्यानागस्थाने स्वदेहसा भाणीम् अभिधोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागस्थाने स्वदेहसा भाणीं ऋभूणामादित्यानागस्थाने स्वदेहसा भाणीं विश्वेषां देवानाम् आदित्यानागस्थाने स्वदेहसा भाणीं संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः रस्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वदेहसा भाणीं भ्राजस्य स्थाने स्वदेहसा भाणीं पटरस्य स्थाने स्वदेहसा भाणीं पतङ्गस्य स्थाने स्वदेहसा भाणीं स्वर्णरस्य स्थाने स्वदेहसा भाणीं ज्योतिषीमतस्य स्थाने स्वदेहसा भाणीं विवासस्य स्थाने स्वदेहसा भाणीं कश्यपस्य स्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेढ्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रव्राजमानानागुं रुद्राणागस्थाने स्वदेहसा भाणीं विपदातानागुं रुद्राणागस्थाने स्वदेहसा भाणीं वासुकिवैद्युतानागुं रुद्राणागस्थाने स्वदेहसा भाणीं रजतानागुं रुद्राणागस्थाने स्वदेहसा भाणीं परुषानागुं रुद्राणागस्थाने स्वदेहसा भाणीं श्यामानागुं रुद्राणागस्थाने स्वदेहसा भाणीं कपिलानागुं रुद्राणागस्थाने स्वदेहसा भाणीं अतिलोहितानागुं रुद्राणागस्थाने स्वदेहसा भाणीं ऊर्ध्वानागुं रुद्राणागस्थाने स्वदेहसा भाणीं अवपतन्तीनागुं रुद्राणागस्थाने स्वदेहसा भाणीं वैद्युतानागुं रुद्राणागस्थाने स्वदेहसा भाणीं प्रव्राजमानीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं विवदातीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं वासुकिवैद्यतीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं रजतानागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं परुषानागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं श्यामानागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं कपिलानागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं अतिलोहितीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं ऊर्ध्वानागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं अवपतन्तीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं वैद्युतीनागुं रुद्राणीनागस्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थाने स्वदेहसा भाणीं जातवेदस उपदिश्यस्य स्थाने स्वदेहसा भाणीं सहोजसो दक्षिणदिश्यस्य स्थाने स्वदेहसा भाणीं अजिराप्रभव उपदिश्यस्य स्थाने स्वदेहसा भाणीं वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसा भाणीं नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भाणीं पङ्क्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भाणीं विसर्पिन उपदिश्यस्य स्थाने स्वतेजसा भाणीं ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि दक्षिणापरस्यां दिश्य विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरापरस्यां दिशि विषादी नरकः। उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्न परिपाहि। आयस्मिन् सप्तवासवा इन्द्रियाणि च तत्कृतवित्येते। इन्द्रघोषावो वसुभिः पुरस्तादुपदधतां मनोजवसोऽप्युतृभिर्दक्षिणत उपदधतां प्रचेतावो रुद्रैः पश्चादुपदधतां विश्वकर्माव आदित्यैरुत्तरत उपदधतां त्वष्टावो रूपैरुपरिष्टादुपदधतां संज्ञानं वः पश्चादिति। आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवीं चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्यग्निं एवाहि वायुं एवाहि इन्द्रं एवाहि पूषन् एवाहि देवाः। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायुवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुतां महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसुवरीः पुत्रवत्वाय मे सुताम् अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्त्यम् अपदेवीरितो हितां वज्रं देवीरजीतागुश्चां भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोद्वमुदीशतां भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितै यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवानः सन्तमा भवन्तु। दिव्या आपवोषधयः सुमृडीका सरस्वतीं माते व्योमसन्दृशीम्। योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेदां योपामायतनं वेदां आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्नेरायतनं वेदाम् आयतनवान् भवति। आपो वा अग्नेरायतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायोरायतनं वेदाम् आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। असौ वै तपन्नपामायतनम् आयतनवान् भवति। यो मुष्यतपत आयतनं वेदाम् आयतनवान् भवति। आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेदाम् आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेदाम्। आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति। य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। इमे वै लोका अप्सु प्रतिष्ठिताः तदेषाभ्यनूक्ताम् अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तं वो गृह्णामित्युममिति। इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः। जानुदग्निमुत्तरवेदें खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्स्तीर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति। कस्मा प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते। असौ भुवनेऽप्यनाहिताग्निरेताः तमभितयेता अभीष्टका उपदधाति। अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्दस्म वा आहुस्यण्डिलाः। कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वानः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वाण इति एवासौ यतश्चामतस्याव्यतिपाति तमिति यो अग्नेर्मिथूया वेद मिथुनवान् भवति। आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति। एवं वेद आपो वा इदमासंसलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवत्। तस्यान्तर्मनसि कामः समवर्तताम् इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनूक्तां कामस्तदग्रे समवर्तताधीं मनतो रेतप्रथमय्यदासीत्। सतो बन्धुमसत निरविन्दन्नं हृदि प्रतीष्या कवयो मनीषेति उपैनन्तदुपनमतिं यत्कामो भवति। एवं वेदां सतपोतप्यतां सतपस्तप्त्वां शरीरमधूनुतां तस्य यन्मागुं समासीत्। ततोरुणा केतवो वातरशना ऋषयवदतिष्ठन् येन खाहं ते वैखानसाहं ये वालाहं ते वालकिल्याहं यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीत् मम वैत्मग्मागुंसां समभूतुं नेत्यब्रवीत्। पूर्वमेवाहमिह समितिं तत्पुरुषस्य पुरुषत्वं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीत्। त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति सहित आदायापः अञ्जलिना पुरस्तादुपाददात्। एवाह्येवेति। तत आदित्यवुदतिष्ठतु सा प्राचीदिको अदारुणकेतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिको अदारुणकेतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीधिको अदारुणकेतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोदीचीदिको अदारुणकेतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिको अदारुणकेतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोर्ध्वादिको या विपृशो विपरापतन् ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो हि ते समभवन् विप्रभ्यो हि ते समभवन् तदेषाभ्यनूक्ताम् आपो हयद्बृहतीर्गर्भमायन् दक्षं दधाना जनयन्ते स्वयम्भुं तत इमेऽद्यसृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूत् तस्मादिदगुं सर्वं ब्रह्म स्वयं विति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वावतत् आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनूक्तां विधाय लोकान् विधाय भूतानि विधाय सर्वा प्रदिशो दिशश्च प्रजापतिप्रथमजारुतस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशति य एवं वेद। चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो स्तनयुत्नुर्वृष्टिः तान्वेवावरुन्धे आतपति वर्ष्या गृह्णाति ता पुरस्तादुपदधाति एता वै ब्रह्मवक्षस्या आपः मुखत एव ब्रह्मवक्षसमवरुन्धे तस्मान्मुखतो ब्रह्मवक्षसितरः कोऽप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतीरिव आकूजतीरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्दवोजस्वितरः सम्भार्या गृह्णाति ता मध्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षोपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनां ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेषाभ्यनूक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समितिं शतशश्चैव सहस्रशश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद। जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वा आस्ति यावदेततु यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति। अपामेव मेधमवरुन्धे अदो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्दिया इति वायवस्वारस्मिपतयः लोकं पृणच्छिद्रं पृणां यास्तिस्रः परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चशितयोपदधाति पान्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजा पादः विराज्येव प्रतितिष्ठति ययेतमग्निं चिनुते यवुचैनमेवं वेद अग्निं प्रणीयोपसमाधायां तमभितयेता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः वसुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति अद अस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निनित्यननुषङ्गं मन्यामहे नानावायेतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नाचिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्र्यमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वान इति वृषा वा अग्निः वृषाणो सग्स्पालयेतु हन्येता आस्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसु क्रतुचिन्वीताम् उत्तरवेद्याग्निश्चीयते प्रजाकामश्चिन्वीताम् प्राजापत्यो वा एषोऽग्निः प्राजापत्या प्रजाः प्रजावान् भवति एवं वेदां पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति एवं वेदां वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेदाम् आमया वीचिन्वीताम् आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अविचरग्गश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवच्चसकामस्वर्गकामश्चिन्वीताम् एतावद्वा वा अस्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोत्तपुरीशं कुर्यात् न निष्टीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेर्नतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्नेर्नभ्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते यवुचैनमेवं वेद यमानुकं भुवनाशीषधेमां इन्द्रश्च विश्वेश देवाः यज्ञं च नस्त्वन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सह शीषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीन् दुःखनिधनां प्रतिमुञ्च स्वस्वां पुरं मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नो ते ते देहं कल्पयन्तो माशतेख्यास्मतीरिषतु उत्तिष्ठतमा स्वप्ता अग्निमिच्छध्वं भारताः। राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवा सुवासाः अष्टाचक्राणवद्वारां देवानां पूरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुःकीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशापराजिताम् पराङ्गे त्यज्यामयीं पराङ्गेत्यनासकीं इह चामुत्र चान्वेतीं विद्वान् देवासुरानुवयानुं यत्कुमारीमन्द्रयते यद्योषद्यत्प्रतिव्रतां अरिष्ठै यत्किञ्च क्रियते अग्निस्तदनुवेधति असुतासस्रुतासश्चां यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकतायव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माश्च ऋषिभिरधात् पृश्निवीम् अपेतवीतविषसर्पतातः एतस्तपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्वसानमस्मै यमो ददात्ववसानमस्मै नृमणन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु च ये हिताः रेतपीता आण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेऽहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नागो ब्रह्मिश्रवो रायोधनं पुत्रो नापो देवीरिहायितां विशीर्ष्णीं रुद्रशीर्ष्णीं च अपेतो निरृतगुंहतः परिबाधग्स्वेतकुक्षं निजगगुं शबलोदरं सतान् वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्यं कृत्यां च धीधिरे रदेन किगुं सुखावताम् अग्नेनाशय सन्दृशः पर्जन्याय प्रगायतां दिवस्पुत्राय मीडुषे स नो यवसमिच्छतु इदं वशपर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोताम् मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुविप्लावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यपुरुषीणां पुनर्मामैत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितु मां पुनर्द्रविणमयितु मां यन्मेध्यरेतपृथिवीमस्काणुं यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वक्षसे यन्मे रेतप्रशिष्यते यन्म आजायते पुनः तेन मामृतं कुरु तेन सुप्रयसं कुरु अद्यस्तिरोदा जायतां तव वैश्रवणः सदां तिरोदेहि सपत्नान्नः ये अपोष्ण्यन्ति केचनां त्वास्त्रीं मायां वै श्रवणः रदगुं सहस्रबन्धुरं पुरश्चक्रगुं सहस्रास्वम् आस्तायायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो अस्ति हिरण्यमस्वानु असाम सुमतौ यज्ञियस्यां श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्तां नगुं सगुं हार्यन्नगरन्तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये विततये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अद बलिगुं हृत्वोपतिष्ठेतां क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीः अस्मात् प्रविश्यान्नमद्धीति। अतमग्निमादधीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोदाभूः तिरोदाभुवः तिरोदास्वः तिरोदाभूर्भुवस्वः सर्वेषां लोकानामाधिपत्ये सीदेति। अततमग्निमादधीं अततमग्निमिन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधाभूः स्वाहा तिरोदाभुवः स्वाहा तिरोदास्वस्वाहा तिरोदाभूर्भुवस्वः स्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्हूता भवेयुः अभिब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीतां परस्सुप्तजनाद्वेपि मा स्म प्रमाध्यन्तमाध्यापयेत् सर्वार्धा आसिध्यन्ते य एवं वेदां क्षुद्यन्यतमजानतां सर्वार्धाणसिध्यन्ते यस्ते विघातको भ्राता ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहोति तस्मा इममग्रपिण्डं जुहोमि समेऽर्धान्मा विवधेतुं मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। केतवो अरुणासश्च ऋषयो वातरसनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी। संवत्सरमेतद्व्रतं चरेतु द्वौ वा मासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिसवणमुदकोपस्पर्शे चतुर्दकालपाणभक्षः स्यात् अहरहर्वा भैक्षमस्नीयात् औदुम्बरीभिः समिग्निरग्निं परिचरेत् पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्यायां ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाकाण्डऋषयः अरण्येधीरन् भद्रं कर्णेभिर्धित्वे जपित्वा महानामिनिरुदकगं सग्गस्पर्शां महानामिनीभिरुदकगं सग्गस्पर्शां तमाच आर्यो दद्यात् शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिं एवमपवर्ग्ये धेनुर्दक्षिणां कगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्तिवां एवग्स्वाध्यायधर्मेण अरण्येधीतां तपस्वी पुण्यो भवति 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 तपस्वी पुण्यो भवति। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धस्यवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः।